श्रीगुरुभ्यो नमः। श्यामला नवरत्नमालिका स्तोत्रम्। ओङ्कारपञ्जरसुखीम् उपनिषदुद्यानकेलिकलकण्ठीम् आगमविपिनमयूरीम् आर्यामन्तर्विभावये गौरीम् दयमानदीर्घनयनाम् देशिकरूपेण दर्शिताभ्युदयाम् वामकुचनिहितवीणाम् वरदाम् सङ्गीतमातृकाम् वन्दे श्यामतनुसौकुमार्याम् सौन्दर्यानन्दसम्पदुन्मेषाम् तरुणिमकरुणापूराम् मदजलकल्लोललोचनाम् वन्दे नखमुखमुखरितवीणानादरसास्वादनवनवोल्लासम् मुखमम्ब मोदयतु माम् मुक्ताताटङ्कमुग्धहसितम् ते सरिगमपदनिरताम् ताम् वीणासङ्क्रान्तकान्तहस्ताम् ताम् शान्ताम् मृदुलस्वान्ताम् कुचभरतान्ताम् नमामि शिवकान्ताम् अवटुतटघटितचूलीताडिततालीपलासताटङ्काम् वीणावादनवेलाकम्पितशिरसाम् नमामि मातङ्गीम् वीणारवानुषङ्गम् विकचमुखाम्बोजमाधुरीभृङ्गम् करुणापूरतरङ्गम् कलये मातङ्गकन्यकापाङ्गम् मणिभङ्गमेचकाङ्गीम् मातङ्गीम् नौमि सिद्धमातङ्गीम् यौवनरससारङ्गीम् सङ्गीताम्भोरुहानुभवभृङ्गीम् मेचकमासेचनकम् मिथ्या दृष्टान्तमध्यभागम् ते मातस्तव स्वरूपम् मङ्गलसङ्गीतसौरभम् मन्ये नवरत्नमाल्यमेतद्रचितम् मातङ्गकन्यकाभरणम् यः पठन्ति भक्तियुक्तः स भवेद्वागेश्वरः साक्षात् इति कविकालिदासविरचितम् श्यामला नवरत्नमालिका स्तोत्रम्।